श्री हनुमद्भुजङ्गस्तोत्र उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि
नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी च लङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं
त्रिणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं त्रिणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति।
उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि
नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं
त्रिणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी च लङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटे ध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं क्षणाद्भस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं त्रिणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रां तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी च लङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति उदरान्तरङ्गं सदा रामभक्तं
समुद्दण्डवृत्तिं द्विषदण्डलोलम् अमोघानुभावं तमोघातदक्षं तनुकृत्प्रतापं हनुमन्तमीडे करोद्भासिटङ्कं किरीटिध्वजाङ्कं हृताशेषपङ्कं रणे निर्विशङ्कं त्रिलोकीमृगाङ्कं षडाध्वस्मलङ्कं भजे निष्कलङ्कं हनुमन्तमीडे प्रसन्नानुरागं प्रभाकाञ्चनाङ्गं जगत्क्षेमशौर्यं तुषारादिदैत्यं तृणीभूतहेतिं रणोद्यद्विभूतिं भजे वायुपुत्रं हनुमन्तमीडे रणे भीषणे मेघनादे सनाते सरोषं समारोप्य सौमित्रिमान्ये घनानां सुराणां च मार्गे नटन्तं चलन्तं हनुमन्तमीडे समुद्रान्तरङ्गाङ्कसान्द्रां विनीन्द्रां विलङ्घ्यातितेयः स्तुतो मर्त्यसङ्घे निरातङ्कमानी चलङ्काविशङ्को भवानेव सीता रिहापापहारि नमस्ते महासत्त्ववाहाय तुभ्यं नमस्ते महावज्रदेहाय तुभ्यं नमस्ते कृता रामकार्याय तुभ्यं नमस्ते कृतब्रह्मचर्याय तुभ्यं हनुमद्भुजङ्ग प्रयातं प्रभाते प्रदोषे दिवा चार्धरात्रे च मर्त्यः पठन् दिशि कोऽपि मुक्तान्तराय सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति सदा सर्वदा रामभक्तिं प्रयाति।